अथ 12 स्तोत्रे 8मोऽध्यायः। वन्दिताशेषवन्द्योरुवृन्दारकं चन्दनाचर्चितोदारपीनांसकम् इन्दिराचञ्चलापाङ्गनीराजितं मन्दरोद्धारिवृत्तोद्भुजा भोगिनं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। सृष्टिसंहारलीलाविलासाततं पुष्टषड्गुण्यसद्विग्रहोल्लासिनं दुष्टनिःशेषसंहारकर्मोद्यतं हृष्टपुष्टानुशिष्टप्रजासंशयं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। उन्नतप्रार्थिताशेषसंसाधकं सन्नतालौकिकानन्ददश्रीपदं भिन्नकर्माशय प्राणिसम्प्रेरकं तन्न किं नेति विद्वत्सुमीमांसितं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। विप्रमुख्यैः सदा वेदवादोन्मुखैः सुप्रतापैः क्षितीशेश्वरैश्चार्चितम् अप्रतर्क्योरुसंविद्गुणं निर्मलं सप्रकाशाजरानन्दरूपं परं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। अत्ययो यस्य केनापि न क्वापि प्रत्ययो यद्गुणेषुत्तमानां परः सत्यसङ्कल्प एको वरेण्यो वशी मत्यनूनैः सदा वेदवादोदितः प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। पश्यतां दुःखसन्ताननिर्मूलनं दृश्यतां दृश्यतामित्यजेशार्चितं नश्यतां दूरगं सर्वदाप्यात्मगं वश्यतां स्वेच्छया सज्जनेष्वागतं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। अग्रजं यस्य सर्जाजमग्राकृतिं विग्रहो यस्य सर्वे गुणा एव हि उग्राद्योऽपि यस्यात्मजाग्र्यात्मजः सद्गृहीतः सदा यः परं दैवतं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्। अच्युतो यो गुणैर्नित्यमेवाखिलैः प्रच्युतो शेषदोषैः सदा पूर्तितः उच्यते सर्ववेदोरुवादैरजः स्वर्चितो ब्रह्मरुद्रेन्द्रपूर्वैः सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम्।
धार्यते येन विश्वं सदा जादिकं वार्यते शेषदुःखं निजध्यायिनां पार्यते सर्वमन्यैर्नयत् पार्यते कार्यते चाखिलं सर्वभूतैः सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् सर्वपापानि यत् संस्मृते संक्षयं सर्वदा यान्ति भक्त्या विशुद्धात्मनां शर्वगुर्वादिगीर्वाणसंस्थानदः कुर्वते कर्म यत् प्रीतये सज्जनाः प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् अक्षयं कर्म यस्मिन् परे स्वर्पितं प्रक्षयं यान्ति दुःखानि यन्नामतः अक्षरो योजरः सर्वदैवामृतः कुक्षिगं यस्य विश्वं सदा जादिकं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् नन्दितीर्थोरुसन्नामिनो नन्दिनः सन्दधाना सदा नन्ददेवे मतिं मन्दहासारुणापाङ्गदत्तोन्नतिं नन्दिताशेषदेवादिवृन्दं सदा प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् अखण्डमण्डनम् इति 12 स्तोत्रे 8मोऽध्यायः।